नाटकं समारभ्यते। निखिल जगदधीशं सर्वधी साक्षीभूतं शबलितगुणयोगात् कल्पिते विश्वरङ्गे निरवधि नवनाट्ये नर्तयन्तं नटन्तं प्रणमत विभुमाद्यं सूत्रधारं महान्तं प्रणमत विभुमाद्यं सूत्रधारं महान्तम्। पगरि सरिगा दद पद पगरि गस पद सरिगा पगरि सरिगा दद पद पगरि गस पद सरिगा पगरि सरिगा दद पद पगरि गस पद सरिगा पगरि सरिगा पद सरिगा पगरि सरिगा। आर्ये इतस्तावत्। आर्या इयमस्मि। आर्ये अभिरूपभूयिष्ठा परिषदीय अत्र समुपस्थितानां जनानां मनोविनोदाय किमपि प्रेक्षणीयकं प्रस्तोतव्यं। तत् केन खलु प्रेक्षणीयकेन आराधनीयाः सामाजिकाः? आर्या भारतसम्बन्धिना केनापि रूपकेण युक्तमभिहितम्। परन्तु आम् ज्ञातम् अस्ति अस्ति एकचक्रं नाम रूपकं। पाणिनीये महाशास्त्रे साहित्ये भरतागमे परिणीतमतिश्चक्रे रङ्गनाथ कविः कृतिं परिणीतमतिश्चक्रे रङ्गनाथ कविः कृतिम्। आम् अनेन सामाजिकान् आराधयामः। आर्या प्रथितयशस्कानां पुरातनकवीनां कृतिः वर्तमानकवेः कृतिरियं नूनं स्मारयति। रत्नगर्भा हि भारतभूमिः। रत्नगर्भा हि भारतभूमिः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु स्वस्ति नो बृहस्पतिर्दधातु। तळंगु तक दिक्कु तक तदिगिण तोम तक दिमि तक जणु तक दिमि तक जणु तक दिमि तक जणु तक तई तक दिमि तक जणु तक दिमि तक जणु तक दिमि तक जणु तई तम तक जम तई दीन तक जम तई
योगेन चित्तस्य पदेन वाचा मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि पतञ्जलिं प्राञ्जलिरानतोऽस्मि अहो अहो धन्येयं भारतभूमि। गिरिवनजलपुष्पैः सर्वतः शोभमाना गिरिवनजलपुष्पैः सर्वतः शोभमाना मृदुवः पवमाना मृदुवः पवमाना पावनी रत्नगर्भा शुभचरितविधात्री धर्मशान्त्योत्सवित्री मम हृदयमुपास्ते सौख्यदात्री प्रजानां मम हृदयमुपास्ते सौख्यदात्री प्रजानाम् वेद वेदांग विदुषा समस्त जन कल्याणकांक्षिणां जन्मभूमिरियम्। साधुकलु इदमुच्यते एतद्देश प्रसूतस्य सकाशादग्रजन्मनः स्वं स्वं चरित्रं शिक्षेरन् पृथिव्यां सर्वमानवाः इति। परन्तु कालमहिमा दुरत्ययः उत्पद्यते किल जनो यो दुर्मनायते गुणेषु। यः एषः सनातनीं सूनृतां संस्कृतवाणीं न्युङ्गति शौरीं प्रभाम् अपावति चान्द्रमसि पटेन आच्छादयति। भवति किल
कंटकी तरुः आम्रवणेषु। भारतजननी सम्प्रति सत्यपि प्राच्यसाम्राज्ये सत्सु प्राच्यसुतेष्वपि दुर्जनैरभिभूतैषा कुन्तीव परिशोचति। दुर्जनैरभिभूतैषा कुन्तीव परिशोचति। दुर्जनैरभिभूतैषा कुन्तीव परिशोचति। अहमस्मि कुन्ती भोजेन पालिता कुन्ती इति विश्रुतालोके। पितृसङ्केतितं पृथा इति नामधेयं तु जनैर्विस्मृतप्रायः। शूरसेन महाराजो मे पिता, मारिषा च माता। हन्ता स्वप्नायितमिव मे पित्रोः स्मरणम्। नारीणां सौख्यत्रयम् आमनन्ति वृद्धाः। शैशवे पितृसौख्यं, यौवने पतिसौख्यं, वार्धके पुत्रसौख्यं चेति। अहं तु सौख्यत्रयेणापि वञ्चितास्मि मन्दभाग्या। शैशवेव माता पितृभ्यां विरहिता कुन्ती भोजाय दत्तास्मि। यौवने च पाण्डुचक्रवर्तिनः पट्टाभिषिक्ता महिषी क्षणम् अन्वभवं राजभोगं विद्युद्विलसितमिव यामिनी। शापोपहतेन भर्त्रा सह वनाद्वनम् अटन्ति। तेनापि विप्रयुक्ता। वार्धके च गतिरीदृशी। हन्ता अस्ति कुरु पितामहः परपुरञ्जयो भीष्मः। अस्ति मे देवरो महामना धृतराष्ट्रः। अस्ति च विद्यागुरु द्रोणाचार्यः कृपाचार्यश्च। परं द्वेधा विभक्तं तु भारतसाम्राज्यं दायादमात्सर्येण केवलम्। पञ्चमे पुत्राः सन्ति देवेन्द्रकल्पाः, भरतवंशप्रदीपाः। ओहो दैवपारुष्यम्। एकचक्रायां एते भिक्षामटन्ति। कष्टं भो कष्टम्। भाग्यशाली प्रसूतव्यो, न शूरो न च पण्डितः। शूराश्च कृतविद्याश्च मत्पुत्रा भैक्षजीविनः।
कस्यापि वंशे विशधे हिमांशो दायादता पाण्डुमहीश्वरस्य भैक्षेन वृत्ति परगेहवासः भीमसेनं दिगिमौ च बाहु दिग्भीमसेनं दिगिमौ च बाहु सोद्वेगैव लक्ष्यते वत्सो भीमः साधु लक्षितम् सवित्री शूराणां कुरुकुल महिषस्य महिषी स्वपुत्रैरानीते कतिपय दिग्गृहेभ्यः प्रतिदिनं कदन्ने सन्धत्ते यदि सकुतुकं दृष्टियुगलं कथं सीमन्तिन्यः प्रसवमभिकाङ्क्षेयुरपराः वत्स किम् अवाच्यमभिहितं केनापि कुटुम्बिना अवाच्यं वाच्यं अवाच्यं वाच्यं वा किमिव चरतां भैक्ष्यमनिशं प्रहारं हारं वा करैः समानं गणयति धनुः सज्यं त्यक्त्वा ददति यदि मे पाण्डुतनयाः कपालं तच्चित्रं दलति न हि ते अद्यापि हृदयं भीमसेन नूनं वज्रहृदयास्मि मन्दभाग्या अम्बा अलं रुदित्वा ननु क्षत्रियासि प्रवृद्धो यः पूर्वं विषमविषदिग्धान्न हविषा प्रदीप्तो यो लाक्षाग्रहदहनमित्रेण मरुता समिन्धे क्रोधाग्निर्ममस धृतराष्ट्रस्य तनयान् खलान् भस्मीकर्तुम् यदि न रुन्धेऽत्र भवति वत्स क्षमा हि परमं धनं क्षमा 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 किमिवास्ति भिक्षुकाणाम् अपरं धनं सत्यं सत्यं माता पिता ज्ञानं धर्मो भ्राता दया सखा शान्तिः पत्नी क्षमा पुत्रः षडेते मम बान्धवाः समागताः शमिनां धुरन्धराः वत्स पाण्डव धुरन्धरो हि भवान् यस्य बाहुबलमाश्रित्य रक्षिता वयं लाक्षागृह हुताशना सोऽयं रक्ष्यत इदानीं सोदरैरानीतेन भिक्षान्नेन वत्स त्यज मानसं कषायं दैवं हि दुरतिक्रमम् दैवं पृष्ठतः कृत्वा पौरुषमाश्रयन्ते पुरुषर्षभाः पश्य चापाचार्य स्त्रिभुवनजयी शस्त्रविद्या गुरुर्मे नासारज्ज्वा पशुरिव मया यस्य कारुण्यलेशात् कृष्टो युद्धे निखिल बलमुच्छिद्य पाञ्चालराजः सोऽहं धन्वी यदि नरपते किंकरं विद्धि दैवं वत्स अर्जुन जानामि ते पराक्रमं समर्थोऽसि शत्रुनिबर्हणे किन्तु पितृव्यस्य धृतराष्ट्रस्य अभिमतमविज्ञाय नास्माभिश्चेष्टितव्यम् न खलु न विज्ञायते तदभिमतं सोऽयं पितृव्यः पितेव पालितो येन जन्मान्धश्चक्रवर्तिना तस्यात्मजान् निर्विशङ्कं यो निष्कासितवान् गृहात् वत्स अस्ति पितामहो भीष्मः अस्ति च धनुराचार्यो द्रोणः तौ किल अस्माकं हितं द्रक्ष्यतः आर्य निर्मलं हृदयं किल सर्वम् आत्मनीनम् आकलयति पश्य वयं पितृव्यसम्मानात् प्रयान्तो वारणावतम् मृगा इव वधस्थानं ताभ्यामेव अनुमोदिताः सम्यगाः सहदेव कर्तुर्विनिन्दितं कर्म तथा तदनुमोदितुः अन्तरं नैव पश्यामि सर्पसौनिकयोरिव सर्वे भवन्तो विनीताः सुष्ठु मन्त्रयन्ते
परिपालयन्तु भगवतो वेदव्यासमहर्षेर्वचनं यदाह तत्र भवान् अस्माकम् एकचक्रानगरवासमुद्दिश्य वसतेः प्रतिच्छन्न ममागमनकाङ्क्षिणः इति। आम्, युज्यते। पुत्रकाः आगच्छत, विभजामि भैक्ष्यम्। अये, किन्तु खलु प्रतिवेशिगृहे रोदनध्वनिरिव श्रूयते। अङ्ग पश्यामि। नास्त्यत्र सुकलेशः जन्म प्रभृति धर्मे श्रद्धालुनः श्रान्तं मया न स्मरामि जातु चित् धर्मे मम स्खलितम् कोऽयं धर्मो यो न रक्षति यमाश्रित्य महापङ्क इव गजः सीदः मोक्षस्तु नभसः पृष्ठे अर्थकामावेव पुरुषार्थौ यदि राजा सम्यक् पालयति राजानं प्रथमं विन्दे ततो भार्यां ततो धनम् इत्यस्ति नीतिविदां वचनं। मया तु विपर्यासितम्। ब्राह्मणे न त्वया मम वचनं श्रुतं येनेयं विपत्तिः शिरसि निपतिता। आर्य, जानासि त्वयि मे भक्ति, किं वा दुरनुष्ठितं मया। स्मरसि यन्मया नगरात् अन्यत्र गन्तुं व्यवसितं दुर्बलो दुर्भेदश्चास्य नगरस्य राजा अत्र निवासो नास्माकं क्षेमङ्करः इत्यसकृदुक्तं मया। त्वया तु नानुमोदितं न विमृष्टम्। इह जाता विवृतास्मि माता पितरौ चात्र निवसतः इत्युक्तवती त्वम् अदूरदर्शिनी खल्वसि। पश्य इदानीं तु स्वर्गतस्ते पिता वृद्धो माता चानुगता पतिं बान्धवा भूतपूर्वाश्च का तवात्र पुरे रतिः। आर्य, अनन्तरास्मि। साध्वी, शोक निर्विण्णेन किमपि मया जल्पितं मा भूत् विषादः। सर्वदा हि त्वं सुशीला सत्त्वसम्पन्ना सहधर्मचरी मम सखी च अपत्यजननी मातेव शुभकाङ्क्षिणी। पश्य का गतिरिदानीं। यद्यहं बकासुरस्य भक्षो भविष्यामि को न त्वां पुत्रौ च पालयिष्यति। पुरुष्टिवाताहतं जीर्णकुट्टिमिव शीर्यते कुटुम्बकमिदम्। न च एकाकिनी शक्नोषि दुरं वोढुम्। न खल्वेकचक्रो न तो गच्छति। आर्य, अलं चिन्तय, अहमेव यास्यामि राक्षसनिकटम्। अयं हि परमो धर्मो नारीणां सम्प्रकीर्तितः। प्राणानपि परित्यज्य यद्वर्तुर्हितरक्षणम्। भद्रे एवं वोचः कुमारं कन्यकाञ्चैव
प्रसूय कुलतारिणी दैत्याय चेत् बलिं दद्यां धिं मे कृपण जीवितम् ममैव जीवितस्यार्थे पत्नीं कल्याणिनीं सतीं किं नु जह्यां सुखापेक्षी मतिहीनस्त्रयीमिव कष्टं भोः कष्टम्। आर्य स्त्री इति मन्यमानः सानुकम्पो भूत्वा स दैत्यो मां विसृजेदपि। सौम्ये न हि व्याघ्रो हरिणीमनुकम्पमानो दुष्टः। अम्बा श्रूयतां मम वचनं तातेन विना कृता त्वं सत्यं प्राणान् न धारयिष्यसि। युवाभ्यां विहीनाहं नैव जीवितुं शक्ष्यामि। सत्येवं कुतो नु जीवितशङ्का ममानुजे बालके। अम्बा धर्मदोऽहं कदाचित् परित्याज्य एव अर्थो हि कन्या परकीय एव। ताता अधुनैव मां परित्यज्य कुलं त्रायस्व। यास्यामि राक्षसमुखकुहरम्। मैवं पुत्रिके नैव श्येनाय धास्यामि प्रियां गृहशकुन्तिकां। कथङ्कारमिदं श्रुत्वा हृदयं मे न धीर्यते। ताता मारुदः, अम्बा मारुदः, अक्का मारुदः, अनेन दण्डेन तं राक्षसं हनिष्यामि। पूजनीय तपोधन कुतो मूलमिदं दुःखं तत्त्वतो ज्ञातुमिच्छामि। ज्ञात्वा च प्रतिकर्तुं यतिष्ये यदि प्रभविष्यामि। तपोधने उपपन्नमेतत् सतां यदन्य दुःखसंवेदनम्। इदं दुःखं मानुषेण व्यपोहितुं न शक्यम्। विशदय विप्रोत्तम यदि वाचि न मत्सरः। हन्तः पराकस्य मे भागधेयम्। गव्यूतिमात्रे नगरात् भको नाम नरभक्षको राक्षसः प्रतिवसति। वैदेशिकी भवतीति ब्रवीमि। अस्य पुरस्य राजा मन्दधीर् दुर्बलश्च। राक्षसवैयाद्यभीतेन राज्ञा तस्मै प्रतिश्रुतम्। प्रतिदिनम् आहारं प्रेषयिष्यामि इति शकटपूर्णं मृष्टान्नं ऋषभौ द्वौ मानुषश्चैकः इति दैत्यस्य भोजनकथा। इदं च बकासुरस्य दैनिकं बलिहरणं प्रतिदिनं पौरैः पर्यायतो देयमिति राजनियोगः। स च वारः श्वः प्रभाते मम पतितः। तदेवं दुःखार्णवे मग्नं मम कुटुम्बकम्। किमध्यवसितं भवता? किमन्यत् श्वः प्रभाते सदारपुत्रः प्रविशामि राक्षसकुक्षिम्। न विषादस्त्वया कार्यः। सन्ति मे पञ्चपुत्राः। तेषु अन्यतमं त्वदर्थे प्रेषयिष्यामि। नैवं तपोधने। नश्वरस्य मम जीवितस्यार्थे किम् अतिथिब्राह्मणं प्राणैर्वियोजयिष्यामि। आगतस्य गृहं घातो नृशंसो लोकगर्हितः। श्रेयान् सदारपुत्रस्य विनाशो अद्य मम स्वयं। सर्वथा नानुमन्ये तवाभिसन्धिम्। ब्रह्मन् अवहितमनाः शृणु। विरम न दृष्टा तादृशी सीमन्तिनी लोके या दुष्टमपि पुत्रं परित्यजेत्। श्रूयताम् नास्ति मे कश्चित् अनिष्टः पुत्रः न च कोऽपि धर्मपथात् चलितः न च त्यजेयम् एकमपि
यदि पुत्रशतं भवेत्। अस्ति मे पुत्रः मन्त्रसिद्धः तेजस्वी वीर्यवान्। बहुधा तस्य मन्त्रवीर्यं परीक्षितं। बलवन्तो महाकाया राक्षसाः तेन निहताः मया दृष्टपूर्वाः। स ते राक्षसबलिं तस्मै नेष्यति, निहनिष्यति च तं दुरात्मानं निश्चयेन। विश्वसिहि। महामातः न मानसी वदत्येवं देवता देवता प्रतिभासि मे। स्थाने मया तपस्तप्तं येनेदानीं प्रसीदसि। रहस्यमेतत् न कदाचन कस्मैचिदपि आख्यातव्यम्। राक्षसं निहतं श्रुत्वा मन्त्रार्थिनो जनाः पुनः मम पुत्रान् स्वार्थाय विप्रकुर्युः। अननुज्ञाता हि गुरुणा मन्त्रविद्या परस्मै न कदाचिदुपदेष्टव्या भवति। सर्वथा गोपनीयमेतत्। मम देवते अनुग्रहीतोऽस्मि। सत्यं खलु महात्मनां वचनं। धर्मो रक्षति रक्षितः, धर्मो रक्षति रक्षितः। मन्ये साधुवनुष्ठितं मया। सत्कृताः सुखं निवसामः खलु तपस्विनो विप्रस्य निवेशने। सदा चिन्तयामि किमस्य प्रियं कुर्यामिति। समुचितोऽयं कालः प्राप्तः प्रत्युपकारस्य। नागायुतबलो मम पुत्रो भीमसेनः। दृष्टं हि तस्य विक्रान्तं जतुगृहे। बलवांश्च हिडिम्बः पिष्टपेशं पेशितः। हनिष्यति मे पुत्रको बकातकम्। चोदयिष्यामि वत्सं भीमसेनं। न जाने किं वक्ष्यति युधिष्ठिरः। दुर्योधन हतक निष्कण्टकं मन्यसे किल हस्तिनावती प्रभुत्वम्। जतुगृह व्यतिकरेण दग्धानवगच्छसि पाण्डुपुत्रान्। निर्लज्ज जीवन्ति पाण्डुपुत्राः। जागत्ययं भीमसेनः तव मृत्युः। गणयस्व गणयस्व दिनानि। हे अम्बा अम्बा किमपि गभीरं चिन्तयसि वा? पुत्रक दैववञ्चिताया मम चिन्ता भवति सह भूः। माता न खलु विमनायितव्यं भवत्या। वीरप्रसूरसि अद्यापि धरते भीमः। व्यपैतु ते शोकः। समयं प्रतीक्षस्व केवलम्। जानामि वत्सा जानामि। सन्ति मे पुत्राः अप्रतिमशूराः गुणशालिनश्चेति प्रत्याशया जीवामि। तदिदानीम् असम्मन्त्र्यपुत्रैः सह किञ्चित् साहसं कृतमिति तप्यते हृदयम्। माता भवत्याः वचनमेव अस्माकं सम्मन्त्रणम्। कदाचिदपि अविमृश्य न क्रियते भीमजनन्या। यदि वा कृतं समीकरिष्यते भीमेन। पुत्रक किञ्चित् प्रतिश्रुतं मया प्रतिवेशिने ब्राह्मणाय। सम्यक् अनुष्ठितम्। आदितेः किल तत्र भवान् उपकर्ता वसति प्रदानेन। आकर्णय अस्य पुरस्य अदूरवर्तिनि पर्वते वसति बकनामा दैत्यः। श्रुतं तस्य दुरात्मनो वृत्तं। पर्यायक्रमेण तस्मै बलिमाहरन्ति पौराः। आम् श्वः प्रभाते भवत्यस्य विप्रस्य पर्यायः। बाढं न चैतावत् मानुषभोजी स राक्षसः श्रूयते। भोज्यसमाहारे मानुषोऽपि तस्मै प्रेषयितव्यः। तस्मात् बालकस्य पिता तपस्वी शोचति। विदितमवशिष्टम्। मत्पुत्रेषु कोऽपि प्रेषयिष्यते इति भवत्या प्रतिश्रुतम्। मातः नास्त्यत्र किमपि अनुशोचितव्यम्। क्षत्रियाण्या यदुचितं
तदनुष्ठितम्। युक्तोऽयं प्रतिश्रवः, श्रोत्रियोऽयं प्रतिवेशी प्रत्युपकारमर्हति। पश्य, भक्ष्यप्रदानेन चिरं पौरैरुपकृता वयं। कृतं प्रतिकृतं भूयात्, एष धर्मः सनातनः। अहमेव बकासुरमभिगमिष्यामि। मातः, तवाशिषा सत्यं बोधयिष्यामि दानवम्। चिरं जीवन्तु नगरे साधवश्च अकुतो भयः। वत्स भीम, अनुरूपमभीतं भरतवंश प्रदीपेन मम पुत्रेण। भक्ष्यभोज्यादिकं मृष्टान्नं शकटपूरं पूरयित्वा प्रेषणीयं भवति राक्षसाय। हा हा, तदेतत् सज्जीक्रियतामिति चोदयिष्यामि ब्राह्मणकुटुम्बम्। अहो प्रियं मे, सज्जीक्रियताम्। अपरमिदं प्रियम् अनुष्ठितं मे भवत्या। भूतमुपाहरिष्यते भोजनम्। अये हर्षेण उत्फुल्लाक्षैव वत्सो भीमः। प्रभूतमुपस्थितं मे भोजनम्। स्थाने खलु प्रहर्षः औदरिकस्य। ओष्ठौ स्फुरत इवाग्रजस्य। पश्यत, बाहू अपि स्फुरतः। अपि हस्तद्वयेन भोक्ष्यसे? तदपि भविष्यति। न केवलं भोजनमुपस्थितम्, आयोधनमपि। आयोधनमिति केन? बकासुरेण। बकासुरेण? अम्ब, किमिदानीम् उपक्षिप्तम्? पुत्रकाः, बकासुरस्य भोजनपरिकल्पनं जानीथ पौराणाम्। तदिदानीं पर्यायपतितं प्रतिवेशिनो ब्राह्मणस्य। ततस्ततः स खल्वेकपुत्रस्तपस्वी भृशं परिदेवयते। ज्ञातमवशिष्टम्। मातः, न खलु भवत्या अध्यवसितं समर्थये। कथं परात्ते धीमन्तं तनयं त्यक्तुमिच्छसि? मोहिता दुःखदोषैः ते बुद्धिः न साधुदर्शि। यस्य वीरस्य भुजबलमाश्रित्य वयं सुखं शेमहे, यच्च चिन्तयन् दुर्योधनो निद्रां न लभते, तस्य वीरस्य प्रेषणं कथं न त्वया संकल्पितम्? अये, अत्याहितम्। अविमृश्यकारी स्त्रीजन। ज्येष्ठ! धर्मं विजानता भवतः धर्मसंग्रहोऽत्र द्रष्टव्यः। न हि मातुराज्ञा प्रत्यादेशमर्हति। वत्स भीमसेन, बलवान् मानुषभोजी स राक्षस इति श्रूयते। राक्षसध्वंसी भीमः स्मर्यते। अलं विशङ्कय हनिष्यामि तं दुरात्मानं। धनुर्धरोऽहम् अनुगमिष्यामि। नैवं, न हि खरदंष्ट्रो मृगादिवः सहायमपेक्षते। इमौ हि पीवरौ बाहू सहायौ सहजौ मम। बकं विध्वंसयिष्यामि सिंहः क्षुद्रमृगं यथा।
कथं हि नाम शक्यम् अहिंसया जीवितम् क्षुधितो व्याघ्रः तृणानि किं भक्षयति सिंहो वा पर्णानि खादति सृष्टिकर्तुर्नियमः एषाय राक्षसकुलजातानां युक्तं मांसभक्षणं नरभक्षणं च नियमं रक्षन्ति इति राक्षसाः अहो मम इदानीम् अतिक्रामति भोजनकालः शून्यं कुरुते पायसं पिबति लट्टुकान् मुखे निक्षिपति मर्दयिष्याम्येनं रे पुरुषो पाय शीघ्रं रे राक्षसापसद एय్ मन्ये ओदनं भोक्ष्यसे भुक्तमस्माभिः अरे वृक्षषण्डान्तरितो वराकः दन्तांस्ते पातयिष्यामि यदि शीघ्रं नागच्छसि ऊर्ध्वमुख पिशाच पश्य मां पुरतः स्थितम् रे मानुषापसद परिवेशय मे भोजनं सर्वं परिवेशितं मदीय जठरस्थाय भगवते हुताशनाय एवं प्रगल्भते वक्तुं तृणकल्पो हि मानुषः स्पर्धते भिन्नशैलेन प्रकटं मृण्मयो गतः अरे दृष्टिदोषो महानेशः यन्मां पश्यसि मानुषं मृत्युं पुरस्थितं विद्धि हन्तुं त्वां धर्मदूषणं कथं मां धर्मदूषणमर्थ अरे कः कल्वधर्मो मया सेवितः नरभक्षणं नरभक्षणं नाम मांसाशिनां राक्षसानां धर्मः नररक्षणं नाम क्षत्रियाणां भूमिपालानां धर्मः क्षत्रियोऽसि बालं क्षत्रियोऽस्मि रक्षिता साधुलोकानां वरिष्ठो बाहुशालिनां
निषोदको हिडिम्बस्याम् मृत्युश्चास्मि भवादृशाम् मम मित्रस्य हिडिम्बस्य हन्ता कौन्तेयो भवान् कामं कौन्तेयोऽस्मि भीमसेनः इदमस्ति मे वागधेयम् चिरान्विष्टो मृगः स्वयमुत्पतितो व्याघ्रः वरम् श्लाघनीयोऽसि मे रिपुः इदं मे स्वस्त्ययनम् यन्मां श्लाघनीयं रिपुं मन्यसे अरे अनुवर्तस्व ते मित्रम् वाचोटा क्षत्रियडिम्ब ग्रहणशस्त्रं शासयामि ते तल्पम् अरे अलं शस्त्रग्रहण विडम्बनेन भीमस्य शत्रुगणमर्दन गर्धनस्य सिंहस्य गजपाटन लम्पटस्य किं मूढ शस्त्रकथया ननु वज्रकल्पः त्वन्मस्तकास्ति विदुरोऽस्ति मम एषा मुष्टिः हते हिडिम्बरिपुण बलीयसि बकासुरे दुर्योधनस्य धूर्तस्य प्रथमं भयमागतम् सत्यमाह दैवी वाक् भगवति जगदम्ब त्वत्प्रसादात् दुरात्मा हत इह बकदैत्यो सन्ति चान्ये बकाभाः वितरबलमथैवं हन्तुमस्माकमेतान् जयतु भुवि नरेन्द्रो धर्मराजश्चिराय
जयतु भुवि नरेन्द्रो धर्मराजश्चिराय जयतु भुवि नरेन्द्रो धर्मराजश्चिराय विजयतां धर्मराजो युधिष्ठिरः विजयतां विजयतां पाणिनीये महाशास्त्रे साहित्ये भरतागमे परिणीतमतिश्चक्रे रङ्गनाथ कविः कृतिम् रङ्गनाथ कविः कृतिम्